ओम श्री गणेशाय नमः। अथ श्री सूर्य कवचम। श्री सूर्य उवाच, सांब सांब महाबाहो शृणु मे कवचम शुभम। त्रैलोक्य मंगलम नाम कवचम परमाद्भुतम। यज्ज्ञात्वा मंत्रवित् सम्यक् फलं प्राप्नोति निश्चितम्। यद्धृत्वा च महादेवो गणानामधिपो भवात्। पठनाद्धारणाद् विष्णुः सर्वेषां पालकः सदा। एवमिन्द्रादयः सर्वे सर्वैश्चर्यमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोऽनुष्टुबुदाहृतः। श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः। यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः। प्रणवो मे शिरः पातु कृणिर्मे पातु बालकम्। सूर्यो व्यान्नयद्वन्द्वम् आदित्यः कर्णयुग्मकम्। अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः। ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी। चंद्रबिंबं विंशदाद्यं पातु मे गुह्यदेशकम्। अक्षरोऽसौ महामन्त्रः सर्वतन्त्रेषु गोपितः। शिवो वह्निसमायुक्तो वामाक्षी बिन्दुभूषितः। एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः। गुह्याद्गुह्यतरो मन्त्रो वाञ्छाचिन्तामणिः स्मृतः। शीर्षादिपादपर्यन्तं सदा पातु मनोत्तमः। इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभं। श्रीप्रदं कान्तिदं नित्यं धनारोग्यविवर्धनं। कुष्ठादिरोगशमनं महाव्याधिविनाशनं। त्रिसन्ध्यं यः पठे नित्यं आरोग्ये बलवान् भवेत्। बहुना किमिहोक्तेन यद्यन्मनसि वर्तते तत्सर्वं भवेत् तस्य। कवचस्य च धारणात् भूतप्रेतपिशाचाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेतालां न द्रष्टुमपि तं शमाः। दूरादेव पलायन्ते तस्य सङ्कीर्तनादपि। ऊर्जपत्रे समालिख्य रोचना गुरुकुंकुमे। रविवारे च संक्रांत्यां सप्तम्यां च विशेषतः। धारयेत् साधकश्रेष्ठः श्रीसूर्यस्य प्रियो भवेत्। त्रिलोहमध्यगं कृत्वा धारयेत् दक्षिणेकरे। शिखायामथवा कण्ठे सोऽपि सूर्यो न संशयः। इति ते कथितं सांबं त्रैलोक्यमङ्गलाभिधां। कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितम्। अज्ञात्वा कवचं दिव्यं योजपेत् सूर्यमुत्तमं। सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। सांब सांब महाबाहो शृणु मे कवचं शुभम्। त्रैलोक्यमङ्गलं नाम कवचं परमाद्भुतं। यज्ज्ञात्वा मन्त्रवित् सम्यक् फलं प्राप्नोति निश्चितं। यद्धृत्वा च महादेवो गणानामधिपो भवात्। पठनाद्धारणाद् विष्णुः सर्वेषां पालकः सदा। एवमिन्द्रादयः सर्वे सर्वैश्चर्यमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोऽनुष्टुबुदाहृतः। श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः। यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः। प्रणवो मे शिरः पातु कृणिर्मे पातु बालकम्। सूर्यो व्यान्नयद्वन्द्वम् आदित्यः कर्णयुग्मकम्। अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः। ह्रीं बीजं मे मुखं पातु
हृदयं भुवनेश्वरी चंद्रबिंबं विंशदाद्यं पातु मे गुह्य देशकं अक्षरोऽसौ महामंत्रः सर्वतंत्रेषु गोपितः शिवो वह्नि समायुक्तो वामाक्षी बिंदुभूषितः एकाक्षरो महामंत्रः श्रीसूर्यस्य प्रकीर्तितः गुह्याद् गुह्यतरो मंत्रो वांछा चिंतामणि स्मृतः शीर्षादिपादपर्यन्तं सदा पातो मनोत्तमः इति ते कथितं दिव्यं त्रिश्लोकेषु दुर्लभं श्रीप्रदं कांतिदं नित्यं धनारोग्य विवर्धनं कुष्ठादि रोग शमनं महाव्याधि विनाशनं त्रिसंध्यं यः पठे नित्यं आरोग्ये बलवान् भवेत् बहुना किमिहोक्तेन यद्यन्मनसि वर्तते तत्सर्वं भवेत् तस्य कवचस्य च धारणात् भूतप्रेतपिशाचाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेतालां न द्रष्टुमपि तं शमाः दूरादेव पलायन्ते तस्य संकीर्तनादपि ऊर्जपत्रे समालिख्य रोचना गुरुकुंकुमे रविवारे च संक्रांत्यां सप्तम्यां च विशेषतः धारयेत् साधकश्रेष्ठः श्रीसूर्यस्य प्रियो भवेत् त्रिलोहमध्यगं कृत्वा धारयेत् दक्षिणेकरे शिखायामथवा कंठे सोपि सूर्यो न संशयः इति ते कथितं सांबं त्रैलोक्यमंगलाभिधां कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितं अज्ञात्वा कवचं दिव्यं योजपेत् सूर्यमुत्तमं सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि सांब सांब महाबाहो शृणु मे कवचं शुभं त्रैलोक्यमंगलं नाम कवचं परमाद्भुतं यज्ज्ञात्वा मंत्रवित्सम्यक् फलं प्राप्नोति निश्चितं यद्धृत्वा च महादेवो गणानामधिपो भवात् पठनाद्धारणाद् विष्णुः सर्वेषां पालकः सदा एवमिन्द्रादयः सर्वे सर्वैश्चर्यमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दोऽनुष्टुबुदाहृतः श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः प्रणवो मे शिरः पातु कृणिर्मे पातु बालकं सूर्यो व्यान्नयद्वन्द्वं मादित्यः कर्णयुग्मकम् अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी चंद्रबिंबं विंशदाद्यं पातु मे गुह्य देशकम् अक्षरोऽसौ महामन्त्रः सर्वतंत्रेषु गोपितः शिवो वह्नि समायुक्तो वामाक्षी बिंदुभूषितः एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः गुह्याद् गुह्यतरो मंत्रो वांछा चिंतामणि स्मृतः शीर्षादिपादपर्यन्तं सदा पातो मनोत्तमः इति ते कथितं दिव्यं त्रिश्लोकेषु दुर्लभं श्रीप्रदं कांतिदं नित्यं धनारोग्य विवर्धनं कुष्ठादि रोग शमनं महाव्याधि विनाशनं त्रिसंध्यं यः पठे नित्यं आरोग्ये बलवान् भवेत् बहुना किमिहोक्तेन यद्यन्मनसि वर्तते तत्सर्वं भवेत् तस्य कवचस्य च धारणात् भूतप्रेतपिशाचाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेतालां न द्रष्टुमपि तं शमाः दूरादेव पलायन्ते
तस्य संकीर्तनादपि पूर्जपत्रे समालिख्य रोचना गुरुकुमकुमे रविवारे च संक्रांत्यां सप्तम्यां च विशेषतः धारयेत् साधकश्रेष्ठः श्रीसूर्यस्य प्रियो भवेत्। त्रिलोहमध्यगं कृत्वा धारयेत् दक्षिणेकरे शिखायामथवा कंठे सोपि सूर्यो न संशयः। इति ते कथितं सांब त्रैलोक्यमंगलाभिधां कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितं अज्ञात्वा कवचं दिव्यं योजपेत् सूर्यमुत्तमं सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। सांब सांब महाबाहो शृणु मे कवचं शुभं त्रैलोक्यमंगलं नाम कवचं परमाद्भुतं यज्ज्ञात्वा मंत्रवित्सम्यक् फलं प्राप्नोति निश्चितं यद्धृत्वा च महादेवो गणानामधिपो भवात् पठनाद्धारणाद् विष्णुः सर्वेषां पालकः सदा एवमिन्द्रादयः सर्वे सर्वैश्चर्यमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोऽनुष्टुबुदाहृतः श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः। यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः प्रणवो मे शिरः पातु कृणिर्मे पातु बालकं सूर्यो व्यान्नयद्वन्द्वं मादित्यः कर्णयुग्मकं अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः। ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी चंद्रबिंबं विंशदाद्यं पातु मे गुह्यदेशकं अक्षरोऽसौ महामन्त्रः सर्वतन्त्रेषु गोपितः। शिवो वह्निसमायुक्तो वामाक्षी बिन्दुभूषितः एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः। गुह्याद्गुह्यतरो मन्त्रो वाञ्छाचिन्तामणिः स्मृतः शीर्षादिपादपर्यन्तं सदा पातु मनोत्तमः। इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभं श्रीप्रदं कान्तिदं नित्यं धनारोग्यविवर्धनं कुष्ठादिरोगशमनं महाव्याधिविनाशनं। त्रिसन्ध्यं यः पठे नित्यं आरोग्ये बलवान् भवेत्। बहुना किमिहोक्तेन यद्यन्मनसि वर्तते तत्सर्वं भवेत् तस्य कवचस्य च धारणात्। भूतप्रेतपिशाचाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेतालां न द्रष्टुमपि तं शमाः। दूरादेव पलायन्ते तस्य संकीर्तनादपि पूर्जपत्रे समालिख्य रोचना गुरुकुमकुमे रविवारे च संक्रांत्यां सप्तम्यां च विशेषतः धारयेत् साधकश्रेष्ठः श्रीसूर्यस्य प्रियो भवेत्। त्रिलोहमध्यगं कृत्वा धारयेत् दक्षिणेकरे शिखायामथवा कंठे सोपि सूर्यो न संशयः। इति ते कथितं सांब त्रैलोक्यमंगलाभिधां कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितं अज्ञात्वा कवचं दिव्यं योजपेत् सूर्यमुत्तमं सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। सांब सांब महाबाहो शृणु मे कवचं शुभं त्रैलोक्यमंगलं नाम कवचं परमाद्भुतं यज्ज्ञात्वा मंत्रवित्सम्यक् फलं प्राप्नोति निश्चितं यद्धृत्वा च महादेवो गणानामधिपो भवात् पठनाद्धारणाद्विष्णुः सर्वेषां पालकः सदा
एवमिन्द्रादयः सर्वे सर्वैश्चर्यमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोऽनुष्टुबुदाहृतः श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः। यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः। प्रणवो मे शिरः पातु कृणिर्मे पातु बालक। सूर्यो व्यान्नयद्वन्द मादित्यः कर्णयुग्मक। अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः। ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी। चन्द्रबिम्बं विंशदाद्यं पातु मे गुह्यदेशकम्। अक्षरोऽसौ महामन्त्रः सर्वतन्त्रेषु गोपितः। शिवो वह्निसमायुक्तो वामाक्षी बिन्दुभूषितः। एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः। गुह्याद्गुह्यतरो मन्त्रो वाञ्छाचिन्तामणिः स्मृतः। शीर्षादिपादपर्यन्तं सदा पातु मनोत्तमः। इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभं। श्रीप्रदं कान्तिदं नित्यं धनारोग्यविवर्धनं। कुष्ठादिरोगशमनं महाव्याधिविनाशनं। त्रिसन्ध्यं यः पठे नित्यं आरोग्ये बलवान् भवेत्। बहुना किमिहोक्तेन यद्यन्मनसि वर्तते तत्सर्वं भवेत्तस्य। कवचस्य च धारणात् भूतप्रेतपिशाचाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेतालां न द्रष्टुमपि तं शमाः। दूरादेव पलायन्ते तस्य सङ्कीर्तनादपि। ऊर्जपत्रे समालिख्य रोचना गुरुकुङ्कुमे। रविवारे च सङ्क्रान्त्यां सप्तम्यां च विशेषतः। धारयेत् साधकश्रेष्ठः श्रीसूर्यस्य प्रियो भवेत्। त्रिलोहमध्यगं कृत्वा धारयेत् दक्षिणेकरे शिखायामथवा कण्ठे। सोऽपि सूर्यो न संशयः। इति ते कथितं साम्बां त्रैलोक्यमङ्गलाभिधां। कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितम्। अज्ञात्वा कवचं दिव्यं योजपेत् सूर्यमुत्तमां। सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। साम्ब साम्ब महाबाहो शृणु मे कवचं शुभम्। त्रैलोक्यमङ्गलं नाम कवचं परमाद्भुतं। यज्ज्ञात्वा मन्त्रवित्सम्यक् फलं प्राप्नोति निश्चितं। यद्धृत्वा च महादेवो गणानामधिपो भवात्। पठनाद्धारणाद्विष्णुः सर्वेषां पालकः सदा। एवमिन्द्रादयः सर्वे सर्वैश्चर्यमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोऽनुष्टुबुदाहृतः श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः। यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः। प्रणवो मे शिरः पातु कृणिर्मे पातु बालक। सूर्यो व्यान्नयद्वन्द मादित्यः कर्णयुग्मकम्। अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः। ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी। चन्द्रबिम्बं विंशदाद्यं पातु मे गुह्यदेशकम्। अक्षरोऽसौ महामन्त्रः सर्वतन्त्रेषु गोपितः। शिवो वह्निसमायुक्तो वामाक्षी बिन्दुभूषितः। एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः। गुह्याद्गुह्यतरो मन्त्रो वाञ्छाचिन्तामणिः स्मृतः। शीर्षादिपादपर्यन्तं सदा पातु मनोत्तमः। इति ते कथितं दिव्यं
त्रिषु लोकेषु दुर्लभं श्रीप्रदं कांतिदं नित्यं धनारोग्य विवर्धनं कुष्ठादि रोग शमनं महाव्याधि विनाशनं त्रिसंध्यं यः पठे नित्यं आरोग्ये बलवान् भवेत् बहुना किमिहोक्तेन यद्यन्मनसि वर्तते तत्सर्वं भवेत् तस्य कवचस्य च धारणात् भूतप्रेतपिशाचाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेतालां न द्रष्टुमपि तं शमाः दूरादेव पलायन्ते तस्य संकीर्तनादपि भोजपत्रे समालिख्य रोचना गुरुकुंकुमे रविवारे च संक्रांत्यां सप्तम्यां च विशेषतः धारयेत् साधकश्रेष्ठः श्रीसूर्यस्य प्रियो भवेत् त्रिलोहमध्यगं कृत्वा धारयेत् दक्षिणेकरे शिखायामथवा कंठे सोपि सूर्यो न संशयः इति ते कथितं सांब त्रैलोक्यमंगलाभिधां कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितं अज्ञात्वा कवचं दिव्यं योजपेत् सूर्यमुत्तमं सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि सांब सांब महाबाहो शृणु मे कवचं शुभं त्रैलोक्यमंगलं नाम कवचं परमाद्भुतं यज्ज्ञात्वा मंत्रवित्सम्यक् फलं प्राप्नोति निश्चितं यद्धृत्वा च महादेवो गणानामधिपो भवात् पठनाद्धारणाद् विष्णुः सर्वेषां पालकः सदा एवमिन्द्रादयः सर्वे सर्वैश्चर्यमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दोऽनुष्टुबुदाहृतः श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः प्रणवो मे शिरः पातु कृणिर्मे पातु बालकं सूर्यो व्यान्नयद्वन्द्वं मादित्यः कर्णयुग्मकं अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी चंद्रबिंबं विंशदाद्यं पातु मे गुह्यदेशकं अक्षरोऽसौ महामन्त्रः सर्वतन्त्रेषु गोपितः शिवो वह्निसमायुक्तो वामाक्षी बिन्दुभूषितः एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः गुह्याद्गुह्यतरो मन्त्रो वाञ्छाचिन्तामणिः स्मृतः शीर्षादिपादपर्यन्तं सदा पातो मनोत्तमः इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभं श्रीप्रदं कांतिदं नित्यं धनारोग्यविवर्धनं कुष्ठादिरोगशमनं महाव्याधिविनाशनं त्रिसंध्यं यः पठे नित्यं आरोग्ये बलवान् भवेत् बहुना किमिहोक्तेन यद्यन्मनसि वर्तते तत्सर्वं भवेत् तस्य कवचस्य च धारणात् भूतप्रेतपिशाचाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेतालां न द्रष्टुमपि तं शमाः दूरादेव पलायन्ते तस्य संकीर्तनादपि भोजपत्रे समालिख्य रोचना गुरुकुंकुमे रविवारे च संक्रांत्यां सप्तम्यां च विशेषतः धारयेत् साधकश्रेष्ठः श्रीसूर्यस्य प्रियो भवेत् त्रिलोहमध्यगं कृत्वा धारयेत् दक्षिणेकरे शिखायामथवा कंठे सोपि सूर्यो न संशयः इति ते कथितं सांब त्रैलोक्यमंगलाभिधां कवचं दुर्लभं लोके
तव स्नेहात् प्रकाशितम् अज्ञात्वा कवचम् दिव्यम् यो जपेत् सूर्यमुत्तमम् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि सांब सांब महाबाहो शृणु मे कवचम् शुभम् त्रैलोक्यमंगलम् नाम कवचम् परमाद्भुतम् यज्ज्ञात्वा मंत्रवित्सम्यक् फलं प्राप्नोति निश्चितं यद्धृत्वा च महादेवो गणानामधिपो भवात् पठनाद्धारणाद् विष्णुः सर्वेषां पालकः सदा एवमिन्द्रादयः सर्वे सर्वैश्चर्यमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दोऽनुष्टुबुदाहृतः श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः प्रणवो मे शिरः पातु कृणिर्मे पातु बालकं सूर्यो व्यान्नयद्वन्द्वं मादित्यः कर्णयुग्मकं अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी चंद्रबिंबं विंशदाद्यं पातु मे गुह्यदेशकं अक्षरोऽसौ महामन्त्रः सर्वतन्त्रेषु गोपितः शिवो वह्निसमायुक्तो वामाक्षी बिन्दुभूषितः एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः गुह्याद्गुह्यतरो मन्त्रो वाञ्छा चिन्तामणिः स्मृतः शीर्षादिपादपर्यन्तं सदा पातु मनोत्तमः इति ते कथितं दिव्यं त्रिश्लोकेषु दुर्लभं श्रीप्रदं कान्तिदं नित्यं धनारोग्यविवर्धनं कुष्ठादिरोगशमनं महाव्याधिविनाशनं त्रिसन्ध्यं यः पठे नित्यं आरोग्यी बलवान् भवेत् बहुना किमिहोक्तेन यद्यन्मनसि वर्तते तत्सर्वं भवेत् तस्य कवचस्य च धारणात् भूतप्रेतपिशाचाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेतालां न द्रष्टुमपि तं शमाः दूरादेव पलायन्ते तस्य संकीर्तनादपि भोजपत्रे समालिख्य रोचना गुरुकुंकुमे रविवारे च संक्रांत्यां सप्तम्यां च विशेषतः धारयेत् साधकश्रेष्ठः श्रीसूर्यस्य प्रियो भवेत् त्रिलोहमध्यगं कृत्वा धारयेत् दक्षिणेकरे शिखायामथवा कण्ठे सोऽपि सूर्यो न संशयः इति ते कथितं साम्बं त्रैलोक्यमङ्गलाभिधां कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितम् अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमं सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि सांब सांब महाबाहो शृणु मे कवचं शुभं त्रैलोक्यमङ्गलं नाम कवचं परमाद्भुतं यज्ज्ञात्वा मन्त्रवित्सम्यक् फलं प्राप्नोति निश्चितं यद्धृत्वा च महादेवो गणानामधिपो भवात् पठनाद्धारणाद् विष्णुः सर्वेषां पालकः सदा एवमिन्द्रादयः सर्वे सर्वैश्चर्यमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दोऽनुष्टुबुदाहृतः श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः प्रणवो मे शिरः पातु कृणिर्मे पातु बालकं सूर्यो व्यान्नयद्वन्द्वं मादित्यः कर्णयुग्मकम् अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः
ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी चंद्रबिंबं विंशदाद्यं पातु मे गुह्यदेशकं अक्षरोऽसौ महामंत्रः सर्वतंत्रेषु गोपितः शिवो वह्निसमायुक्तो वामाक्षी बिंदुभूषितः एकाक्षरो महामंत्रः श्रीसूर्यस्य प्रकीर्तितः गुह्याद् गुह्यतरो मंत्रो वांछा चिंतामणि स्मृतः शीर्षादिपादपर्यन्तं सदा पातो मनोत्तमः इति ते कथितं दिव्यं त्रिश्लोकेषु दुर्लभं श्रीप्रदं कांतिदं नित्यं धनारोग्य विवर्धनं कुष्ठादिरोगशमनं महाव्याधिविनाशनं त्रिसंध्यं यः पठे नित्यं आरोग्यी बलवान् भवेत् बहुना किमिहोक्तेन यद्यन्मनसि वर्तते तत्सर्वं भवेत् तस्य कवचस्य च धारणात् भूतप्रेतपिशाचाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेतालां न द्रष्टुमपि तं शमाः दूरादेव पलायन्ते तस्य संकीर्तनादपि भोजपत्रे समालिख्य रोचना गुरुकुंकुमे रविवारे च संक्रांत्यां सप्तम्यां च विशेषतः धारयेत् साधकश्रेष्ठः श्रीसूर्यस्य प्रियो भवेत् त्रिलोहमध्यगं कृत्वा धारयेत् दक्षिणेकरे शिखायामथवा कंठे सोपि सूर्यो न संशयः इति ते कथितं सांबं त्रैलोक्यमंगलाभिधां कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितं अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमं सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि सांब सांब महाबाहो शृणु मे कवचं शुभं त्रैलोक्यमंगलं नाम कवचं परमाद्भुतं यज्ज्ञात्वा मंत्रवित्सम्यक् फलं प्राप्नोति निश्चितं यद्धृत्वा च महादेवो गणानामधिपो भवात् पठनाद्धारणाद् विष्णुः सर्वेषां पालकः सदा एवमिन्द्रादयः सर्वे सर्वैश्चर्यमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दोऽनुष्टुबुदाहृतः श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः प्रणवो मे शिरः पातु कृणिर्मे पातु बालकं सूर्यो व्यान्नयद्वन्द्वं मादित्यः कर्णयुग्मकम् अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी चंद्रबिंबं विंशदाद्यं पातु मे गुह्यदेशकम् अक्षरोऽसौ महामन्त्रः सर्वतंत्रेषु गोपितः शिवो वह्निसमायुक्तो वामाक्षी बिंदुभूषितः एकाक्षरो महामंत्रः श्रीसूर्यस्य प्रकीर्तितः गुह्याद् गुह्यतरो मंत्रो वांछा चिंतामणि स्मृतः शीर्षादिपादपर्यन्तं सदा पातो मनोत्तमः इति ते कथितं दिव्यं त्रिश्लोकेषु दुर्लभं श्रीप्रदं कांतिदं नित्यं धनारोग्य विवर्धनं कुष्ठादिरोगशमनं महाव्याधिविनाशनं त्रिसंध्यं यः पठे नित्यं आरोग्यी बलवान् भवेत् बहुना किमिहोक्तेन यद्यन्मनसि वर्तते तत्सर्वं भवेत् तस्य कवचस्य च धारणात् भूतप्रेतपिशाचाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेतालां न द्रष्टुमपि तं शमाः
दूरादेव पलायन्ते तस्य संकीर्तनादपि भोजपत्रे समालिख्य रोचना गुरुकुमकुमे रविवारे च संक्रांत्यां सप्तम्यां च विशेषतः धारयेत् साधकश्रेष्ठः श्रीसूर्यस्य प्रियो भवेत्। त्रिलोहमध्यगं कृत्वा धारयेत् दक्षिणेकरे शिखायामथवा कंठे सोपि सूर्यो न संशयः इति ते कथितं सांब त्रैलोक्यमंगलाभिधां कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितं अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमं सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। सांब सांब महाबाहो शृणु मे कवचं शुभं त्रैलोक्यमंगलं नाम कवचं परमाद्भुतं यज्ज्ञात्वा मंत्रवित्सम्यक् फलं प्राप्नोति निश्चितं यद्धृत्वा च महादेवो गणानामधिपो भवात् पठनाद्धारणाद् विष्णुः सर्वेषां पालकः सदा एवमिन्द्रादयः सर्वे सर्वैश्चर्यमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोऽनुष्टुबुदाहृतः श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः प्रणवो मे शिरः पातु कृणिर्मे पातु बालकं सूर्यो व्यान्नयद्वन्द्वं मादित्यः कर्णयुग्मकं अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी चंद्रबिंबं विंशदाद्यं पातु मे गुह्यदेशकं अक्षरोऽसौ महामन्त्रः सर्वतन्त्रेषु गोपितः शिवो वह्निसमायुक्तो वामाक्षी बिन्दुभूषितः एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः गुह्याद्गुह्यतरो मन्त्रो वाञ्छा चिन्तामणिः स्मृतः शीर्षादिपादपर्यन्तं सदा पातो मनोत्तमः। इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभं श्रीप्रदं कान्तिदं नित्यं धनारोग्यविवर्धनं कुष्ठादिरोगशमनं महाव्याधिविनाशनं त्रिसन्ध्यं यः पठे नित्यं आरोग्यी बलवान् भवेत्। बहुना किमिहोक्तेन यद्यन्मनसि वर्तते तत्सर्वं भवेत् तस्य कवचस्य च धारणात्। भूतप्रेतपिशाचाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेतालां न द्रष्टुमपि तं शमाः दूरादेव पलायन्ते तस्य संकीर्तनादपि भोजपत्रे समालिख्य रोचना गुरुकुमकुमे रविवारे च संक्रांत्यां सप्तम्यां च विशेषतः धारयेत् साधकश्रेष्ठः श्रीसूर्यस्य प्रियो भवेत्। त्रिलोहमध्यगं कृत्वा धारयेत् दक्षिणेकरे शिखायामथवा कंठे सोपि सूर्यो न संशयः इति ते कथितं सांब त्रैलोक्यमंगलाभिधां कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितं अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमं सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। सांब सांब महाबाहो शृणु मे कवचं शुभं त्रैलोक्यमंगलं नाम कवचं परमाद्भुतं यज्ज्ञात्वा मंत्रवित्सम्यक् फलं प्राप्नोति निश्चितं यद्धृत्वा च महादेवो गणानामधिपो भवात् पठनाद्धारणाद् विष्णुः
सर्वेषां पालकः सदा एवमिन्द्रादयः सर्वे सर्वैश्चर्यमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोऽनुष्टुबुदाहृतः श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः। यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः। प्रणवो मे शिरः पातु कृणिर्मे पातु बालक। सूर्यो व्यान्नयद्वन्द मादित्यः कर्णयुग्मक। अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः। ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी। चन्द्रबिम्बं विंशदाद्यं पातु मे गुह्यदेशकम्। अक्षरोऽसौ महामन्त्रः सर्वतन्त्रेषु गोपितः। शिवो वह्निसमायुक्तो वामाक्षी बिन्दुभूषितः। एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः। गुह्याद्गुह्यतरो मन्त्रो वाञ्छाचिन्तामणिः स्मृतः। शीर्षादिपादपर्यन्तं सदा पातु मनोत्तमः। इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभं। श्रीप्रदं कान्तिदं नित्यं धनारोग्यविवर्धनं कुष्ठादिरोगशमनं महाव्याधिविनाशनं। त्रिसन्ध्यं यः पठे नित्यं आरोग्ये बलवान् भवेत्। बहुना किमिहोक्तेन यद्यन्मनसि वर्तते तत्सर्वं भवेत् तस्य। कवचस्य च धारणात् भूतप्रेतपिशाचाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेतालां न द्रष्टुमपि तं शमाः। दूरादेव पलायन्ते तस्य सङ्कीर्तनादपि। भोर्जपत्रे समालिख्य रोचना गुरुकुङ्कुमे। रविवारे च सङ्क्रान्त्यां सप्तम्यां च विशेषतः धारयेत् साधकश्रेष्ठः श्रीसूर्यस्य प्रियो भवेत्। त्रिलोहमध्यगं कृत्वा धारयेत् दक्षिणेकरे शिखायामथवा कण्ठे। सोऽपि सूर्यो न संशयः। इति ते कथितं साम्ब त्रैलोक्यमङ्गलाभिधां। कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितम्। अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमं सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। साम्ब साम्ब महाबाहो शृणु मे कवचं शुभम्। त्रैलोक्यमङ्गलं नाम कवचं परमाद्भुतं। यज्ज्ञात्वा मन्त्रवित्सम्यक् फलं प्राप्नोति निश्चितं। यद्धृत्वा च महादेवो गणानामधिपो भवात्। पठनाद्धारणाद्विष्णुः सर्वेषां पालकः सदा एवमिन्द्रादयः सर्वे सर्वैश्चर्यमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोऽनुष्टुबुदाहृतः श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः। यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः। प्रणवो मे शिरः पातु कृणिर्मे पातु बालक। सूर्यो व्यान्नयद्वन्द मादित्यः कर्णयुग्मक। अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः। ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी। चन्द्रबिम्बं विंशदाद्यं पातु मे गुह्यदेशकम्। अक्षरोऽसौ महामन्त्रः सर्वतन्त्रेषु गोपितः। शिवो वह्निसमायुक्तो वामाक्षी बिन्दुभूषितः। एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः। गुह्याद्गुह्यतरो मन्त्रो वाञ्छाचिन्तामणिः स्मृतः। शीर्षादिपादपर्यन्तं सदा पातु मनोत्तमः।
इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभं श्रीप्रदं कांतिदं नित्यं धनारोग्य विवर्धनं कुष्ठादि रोग शमनं महाव्याधि विनाशनं त्रिसंध्यं यः पठे नित्यं आरोग्यी बलवान् भवेत् बहुना किमिहोक्तेन यद्यन्मनसि वर्तते तत्सर्वं भवेत् तस्य कवचस्य च धारणात् भूतप्रेतपिशाचाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेतालां न द्रष्टुमपि तं शमाः दूरादेव पलायन्ते तस्य संकीर्तनादपि भोजपत्रे समालिख्य रोचना गुरुकुमकुमे रविवारे च संक्रांत्यां सप्तम्यां च विशेषतः धारयेत् साधकश्रेष्ठः श्रीसूर्यस्य प्रियो भवेत् त्रिलोहमध्यगं कृत्वा धारयेत् दक्षिणेकरे शिखायामथवा कंठे सोपि सूर्यो न संशयः इति ते कथितं सांबं त्रैलोक्यमंगलाभिधां कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितं अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमं सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि सांब सांब महाबाहो शृणु मे कवचं शुभं त्रैलोक्यमंगलं नाम कवचं परमाद्भुतं यज्ज्ञात्वा मंत्रवित्सम्यक् फलं प्राप्नोति निश्चितं यद्धृत्वा च महादेवो गणानामधिपो भवात् पठनाद्धारणाद् विष्णुः सर्वेषां पालकः सदा एवमिन्द्रादयः सर्वे सर्वैश्चर्यमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दोऽनुष्टुबुदाहृतः श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः प्रणवो मे शिरः पातु कृणिर्मे पातु बालकं सूर्यो व्यान्नयद्वन्द्वं मादित्यः कर्णयुग्मकं अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी चन्द्रबिम्बं विंशदाद्यं पातु मे गुह्यदेशकं अक्षरोऽसौ महामन्त्रः सर्वतन्त्रेषु गोपितः शिवो वह्निसमायुक्तो वामाक्षी बिन्दुभूषितः एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः गुह्याद्गुह्यतरो मन्त्रो वाञ्छाचिन्तामणिः स्मृतः शीर्षादिपादपर्यन्तं सदा पातो मनोत्तमः इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभं श्रीप्रदं कांतिदं नित्यं धनारोग्यविवर्धनं कुष्ठादिरोगशमनं महाव्याधिविनाशनं त्रिसंध्यं यः पठे नित्यं आरोग्यी बलवान् भवेत् बहुना किमिहोक्तेन यद्यन्मनसि वर्तते तत्सर्वं भवेत् तस्य कवचस्य च धारणात् भूतप्रेतपिशाचाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेतालां न द्रष्टुमपि तं शमाः दूरादेव पलायन्ते तस्य संकीर्तनादपि भोजपत्रे समालिख्य रोचना गुरुकुमकुमे रविवारे च संक्रांत्यां सप्तम्यां च विशेषतः धारयेत् साधकश्रेष्ठः श्रीसूर्यस्य प्रियो भवेत् त्रिलोहमध्यगं कृत्वा धारयेत् दक्षिणेकरे शिखायामथवा कंठे सोपि सूर्यो न संशयः इति ते कथितं सांबं त्रैलोक्यमंगलाभिधां
कवचम दुर्लभम लोके तव स्नेहात् प्रकाशितम् अज्ञात्वा कवचम दिव्यम् यो जपेत् सूर्यमुत्तमम् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि सांब सांब महाबाहो शृणु मे कवचम शुभम् त्रैलोक्यमंगलम् नाम कवचम परमाद्भुतम् यज्ज्ञात्वा मंत्रवित्सम्यक् फलं प्राप्नोति निश्चितम् यद्धृत्वा च महादेवो गणानामधिपो भवात् पठनाद्धारणाद् विष्णुः सर्वेषां पालकः सदा एवमिन्द्रादयः सर्वे सर्वैश्चर्यमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दोऽनुष्टुबुधाहृतः श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः प्रणवो मे शिरः पातु कृणिर्मे पातु बालकम् सूर्यो व्यान्नयद्वन्द्वम् मादित्यः कर्णयुग्मकम् अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी चंद्रबिंबं विंशदाद्यं पातु मे गुह्यदेशकं अक्षरोऽसौ महामंत्रः सर्वतंत्रेषु गोपितः शिवो वह्निसमायुक्तो वामाक्षी बिंदुभूषितः एकाक्षरो महामंत्रः श्रीसूर्यस्य प्रकीर्तितः गुह्याद् गुह्यतरो मंत्रो वांछा चिंतामणि स्मृतः शीर्षादिपादपर्यन्तं सदा पातो मनोत्तमः इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभं श्रीप्रदं कांतिदं नित्यं धनारोग्यविवर्धनं कुष्ठादिरोगशमनं महाव्याधिविनाशनं त्रिसंध्यं यः पठे नित्यं आरोगी बलवान् भवेत् बहुना किमिहोक्तेन यद्यन्मनसि वर्तते तत्सर्वं भवेत् तस्य कवचस्य च धारणात् भूतप्रेतपिशाचाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेतालां न द्रष्टुमपि तं शमाः दूरादेव पलायन्ते तस्य संकीर्तनादपि भोजपत्रे समालिख्य रोचना गुरुकुमकुमे रविवारे च संक्रांत्यां सप्तम्यां च विशेषतः धारयेत् साधकश्रेष्ठः श्रीसूर्यस्य प्रियो भवेत् त्रिलोहमध्यगं कृत्वा धारयेत् दक्षिणेकरे शिखायाम् अथवा कंठे सोपि सूर्यो न संशयः इति ते कथितं सांब त्रैलोक्यमंगलाभिधां कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितं अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमं सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि सांब सांब महाबाहो शृणु मे कवचं शुभम् त्रैलोक्यमंगलं नाम कवचं परमाद्भुतं यज्ज्ञात्वा मंत्रवित्सम्यक् फलं प्राप्नोति निश्चितं यद्धृत्वा च महादेवो गणानामधिपो भवात् पठनाद्धारणाद् विष्णुः सर्वेषां पालकः सदा एवमिन्द्रादयः सर्वे सर्वैश्चर्यमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दोऽनुष्टुबुधाहृतः श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः प्रणवो मे शिरः पातु कृणिर्मे पातु बालकम् सूर्यो व्यान्नयद्वन्द्वम् मादित्यः कर्णयुग्मकम् अष्टाक्षरो महामन्त्रः
सर्वाभीष्टफलप्रदः ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी चंद्रबिंबं विंशदाद्यं पातु मे गुह्यदेशकं अक्षरोऽसौ महामंत्रः सर्वतंत्रेषु गोपितः शिवो वह्निसमायुक्तो वामाक्षी बिंदुभूषितः एकाक्षरो महामंत्रः श्रीसूर्यस्य प्रकीर्तितः गुह्याद् गुह्यतरो मंत्रो वांछा चिंतामणि स्मृतः शीर्षादिपादपर्यन्तं सदा पातो मनोत्तमः इति ते कथितं दिव्यं त्रिश्लोकेषु दुर्लभं श्रीप्रदं कांतिदं नित्यं धनारोग्यविवर्धनं कुष्ठादिरोगशमनं महाव्याधिविनाशनं त्रिसंध्यं यः पठे नित्यं आरोग्यी बलवान् भवेत् बहुना किमिहोक्तेन यद्यन्मनसि वर्तते तत्सर्वं भवेत् तस्य कवचस्य च धारणात् भूतप्रेतपिशाचाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेतालां न द्रष्टुमपि तं शमाः दूरादेव पलायन्ते तस्य संकीर्तनादपि भोजपत्रे समालिख्य रोचना गुरुकुंकुमे रविवारे च संक्रांत्यां सप्तम्यां च विशेषतः धारयेत् साधकश्रेष्ठः श्रीसूर्यस्य प्रियो भवेत् त्रिलोहमध्यगं कृत्वा धारयेत् दक्षिणेकरे शिखायामथवा कंठे सोपि सूर्यो न संशयः इति ते कथितं सांबं त्रैलोक्यमंगलाभिधां कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितं अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमं सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि सांब सांब महाबाहो शृणु मे कवचं शुभं त्रैलोक्यमंगलं नाम कवचं परमाद्भुतं यज्ज्ञात्वा मंत्रवित्सम्यक् फलं प्राप्नोति निश्चितं यद्धृत्वा च महादेवो गणानामधिपो भवात् पठनाद्धारणाद् विष्णुः सर्वेषां पालकः सदा एवमिन्द्रादयः सर्वे सर्वैश्चर्यमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दोऽनुष्टुबुधाहृतः श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः प्रणवो मे शिरः पातु कृणिर्मे पातु बालकं सूर्यो व्यान्नयद्वन्द्वं मादित्यः कर्णयुग्मकम् अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी चंद्रबिंबं विंशदाद्यं पातु मे गुह्यदेशकम् अक्षरोऽसौ महामन्त्रः सर्वतंत्रेषु गोपितः शिवो वह्निसमायुक्तो वामाक्षी बिंदुभूषितः एकाक्षरो महामंत्रः श्रीसूर्यस्य प्रकीर्तितः गुह्याद् गुह्यतरो मंत्रो वांछा चिंतामणि स्मृतः शीर्षादिपादपर्यन्तं सदा पातो मनोत्तमः इति ते कथितं दिव्यं त्रिश्लोकेषु दुर्लभं श्रीप्रदं कांतिदं नित्यं धनारोग्यविवर्धनं कुष्ठादिरोगशमनं महाव्याधिविनाशनं त्रिसंध्यं यः पठे नित्यं आरोग्यी बलवान् भवेत् बहुना किमिहोक्तेन यद्यन्मनसि वर्तते तत्सर्वं भवेत् तस्य कवचस्य च धारणात् भूतप्रेतपिशाचाश्च यक्षगन्धर्वराक्षसाः
ब्रह्म राक्षस वेतालां न द्रष्टुमपि तं शमाः दूरा देव पलायन्ते तस्य संकीर्तनादपि भोजपत्रे समालिख्य रोचना गुरुकुमकुमे रविवारे च संक्रांत्यां सप्तम्यां च विशेषतः धारयेत् साधकश्रेष्ठः श्रीसूर्यस्य प्रियो भवेत् त्रिलोहमध्यगं कृत्वा धारयेत् दक्षिणेकरे शिखायाम् अथवा कंठे सोपि सूर्यो न संशयः इति ते कथितं सांब त्रैलोक्यमंगलाभिधां कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितं अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमं सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि सांब सांब महाबाहो शृणु मे कवचं शुभं त्रैलोक्यमंगलं नाम कवचं परमाद्भुतं यज्ज्ञात्वा मंत्रवित्सम्यक् फलं प्राप्नोति निश्चितं यद्धृत्वा च महादेवो गणानामधिपो भवात् पठनाद्धारणाद् विष्णुः सर्वेषां पालकः सदा एवमिन्द्रादयः सर्वे सर्वैश्चर्यमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दोऽनुष्टुबुधाहृतः श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः प्रणवो मे शिरः पातु कृणिर्मे पातु बालकं सूर्यो व्यान्नयद्वन्द्वं मादित्यः कर्णयुग्मकं अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी चंद्रबिंबं विंशदाद्यं पातु मे गुह्यदेशकं अक्षरोऽसौ महामन्त्रः सर्वतन्त्रेषु गोपितः शिवो वह्निसमायुक्तो वामाक्षी बिन्दुभूषितः एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः गुह्याद्गुह्यतरो मन्त्रो वाञ्छा चिन्तामणिः स्मृतः शीर्षादिपादपर्यन्तं सदा पातु मनोत्तमः इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभं श्रीप्रदं कान्तिदं नित्यं धनारोग्यविवर्धनं कुष्ठादिरोगशमनं महाव्याधिविनाशनं त्रिसन्ध्यं यः पठे नित्यं आरोग्यी बलवान् भवेत् बहुना किमिहोक्तेन यद्यन्मनसि वर्तते तत्सर्वं भवेत् तस्य कवचस्य च धारणात् भूतप्रेतपिशाचाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेतालां न द्रष्टुमपि तं शमाः दूरादेव पलायन्ते तस्य संकीर्तनादपि भोजपत्रे समालिख्य रोचना गुरुकुमकुमे रविवारे च संक्रांत्यां सप्तम्यां च विशेषतः धारयेत् साधकश्रेष्ठः श्रीसूर्यस्य प्रियो भवेत् त्रिलोहमध्यगं कृत्वा धारयेत् दक्षिणेकरे शिखायाम् अथवा कंठे सोपि सूर्यो न संशयः इति ते कथितं सांब त्रैलोक्यमंगलाभिधां कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितं अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमं सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि सांब सांब महाबाहो शृणु मे कवचं शुभं त्रैलोक्यमंगलं नाम कवचं परमाद्भुतं यज्ज्ञात्वा मंत्रवित्सम्यक् फलं प्राप्नोति निश्चितं यद्धृत्वा च महादेवो
गणानामधिपो भवात् पठनाद्धारणाद् विष्णुः सर्वेषां पालकः सदा एवमिन्द्रादयः सर्वे सर्वैश्चर्यमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोऽनुष्टुबुदाहृतः श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः। यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः। प्रणवो मे शिरः पातु कृणिर्मे पातु बालक। सूर्यो व्यान्नयद्वन्द मादित्यः कर्णयुग्मक। अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः। ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी। चन्द्रबिम्बं विंशदाद्यं पातु मे गुह्यदेशकम्। अक्षरोऽसौ महामन्त्रः सर्वतन्त्रेषु गोपितः। शिवो वह्निसमायुक्तो वामाक्षी बिन्दुभूषितः। एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः। गुह्याद्गुह्यतरो मन्त्रो वाञ्छाचिन्तामणिः स्मृतः। शीर्षादिपादपर्यन्तं सदा पातु मनोत्तमः। इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभं। श्रीप्रदं कान्तिदं नित्यं धनारोग्यविवर्धनं कुष्ठादिरोगशमनं महाव्याधिविनाशनं। त्रिसन्ध्यं यः पठे नित्यं आरोग्ये बलवान् भवेत्। बहुना किमिहोक्तेन यद्यन्मनसि वर्तते तत्सर्वं भवेत् तस्य। कवचस्य च धारणात् भूतप्रेतपिशाचाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेतालां न द्रष्टुमपि तं शमाः। दूरादेव पलायन्ते तस्य सङ्कीर्तनादपि। ऊर्जपत्रे समालिख्य रोचना गुरुकुंकुमे। रविवारे च संक्रांत्यां सप्तम्यां च विशेषतः धारयेत् साधकश्रेष्ठः श्रीसूर्यस्य प्रियो भवेत्। त्रिलोहमध्यगं कृत्वा धारयेत् दक्षिणेकरे शिखायामथवा कण्ठे। सोऽपि सूर्यो न संशयः। इति ते कथितं साम्ब त्रैलोक्यमङ्गलाभिधां। कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितम्। अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमं सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि।